नमस्कार मित्राणि शुभसन्ध्या। तो सम्प्रति वयं संस्कृतकवीनां संस्कृतसाहित्यक्षेत्रे योगदानं सन्दर्भे चर्चां कुर्मः। पूर्वं बहुजनाः अपि कामेण्ट् बाक्स् मध्ये लिखितवन्तः संस्कृतकवीनां योगदानं सन्दर्भे वीडियो आनयन्तु इति। अतः अद्य अस्माकं योजना आसीत् परीक्षणम् अथवा मूल्याङ्कनसन्दर्भे एव संस्कृतशिक्षणविधिसन्दर्भात् एव, किन्तु संस्कृतसाहित्यक्षेत्रे कवीनां सन्दर्भे एव सामान्यरूपेण चर्चां कुर्मः। श्वः रविवासरे वयं सम्पूर्णरूपेण मूल्याङ्कन तथा च परीक्षणसन्दर्भे चर्चां कुर्मः इति। अद्य वयं संस्कृतकवीनां योगदानसन्दर्भे केवलं महाकविभासस्य सन्दर्भे एव चर्चां कुर्मः। महाकविभासस्य कृतीनां विषये अपि जानीमः, पुनश्च तस्य जीवनचरित्रमपि जानीमः। महाकविभासः कश्चन अत्यन्त संस्कृतसाहित्यक्षेत्रे कश्चन महान् कवि वर्तते। संस्कृतसाहित्यक्षेत्रे तस्य अवदानम् अतुलनीयं भवति। अतः तस्य जीवनचरितात् एव अद्य अस्माकं संस्कृतकवीनां सन्दर्भं प्रारम्भं कुर्मः। प्रारम्भिकसमये तस्य परिचयं जानीमः। नाम तु जानीमः एव, अत्यन्तः सामान्यविषयः एव अस्ति, यतोहि भासस्य सन्दर्भे पठामः, अतः तस्य नाम भवति भासः इति। प्रामाणिकजीवनपरिचयं नास्ति। यथा वयम् अन्येषां जीवनपरिचयं वक्तुं शक्नुमः, यथा अहं मम जीवनपरिचयं वक्तुं शक्नोमि, यथा अन्ये ये केपि अत्र एतद् वीडियो पश्यन्ति ते यथा स्वस्य परिचयं वक्तुं शक्नुवन्ति, तथा भासस्य जीवनचरित्रविषये उत्तमरूपेण कुत्रचित् अपि किमपि प्राप्तुं वयं न प्राप्नुमः। प्रायः केवलं भासस्य इति न, अन्येषामपि तथैव अस्ति। कवयः कुत्रापि स्वस्य जीवनचरित्रविषये न लिखन्ति, केवलं बाणभट्ट एव कादम्बरी मध्ये स्वस्य परिचयविषये सामान्यरूपेण वदति। अन्यथा अन्येषां कवीनां तथा परिचयं वयं प्राप्तुं न शक्नुमः। अस्तु, अग्रे अस्ति भासस्य कृते उपाधिः आसीत् धावकः इति। तस्य जन्मकालः प्रायः जनाः चिन्तयन्ति ख्रीष्टपूर्व 100 तः इष्टाब्दमध्ये 200 ख्रीष्टाब्दमध्ये इति। सः वैष्णवधर्मी आसीत्, वैष्णवधर्मस्य एव उपासकः आसीत्। वैदर्भरीत्या कवि आसीत्, वयं सर्वे जानीमः एव, वैदर्भरीत्या कवि आसीत्। पुनश्च गुणः यदि चिन्तयामः, प्रासादमाधुर्यगुणः आसीत्। प्रासादमाधुर्य ओजः त्रयाणाम् एव प्रयोगः स्वस्य कृतिषु एव सः करोति। रसानां विषये यदि चर्चां कुर्मः तर्हि शृङ्गाररसः वीररसस्य एव प्रयोगं भवति। शृङ्गाररसः स्वप्नवासवदतं नाटके भवन्तः द्रष्टुम् अर्हन्ति, किन्तु वीररसस्य यदि पश्यामः तर्हि अन्ये नाटकेषु एव वयं द्रष्टुं पारयामः। उरुभङ्गनाटकं भवतु, कर्णभारं भवतु, एतेषु स्थानेषु वीररसस्य एव प्रयोगं भवति। शैली, तस्य रचनाशैली अत्यन्त सरला भाषा अस्ति। सरलसंस्कृतभाषा एव तस्य वर्तते। अकृत्रिमा शैली अपि वर्तते। अलङ्काराणां विषये यदि वयं चर्चां कुर्मः तर्हि स्वस्य नाटकेषु अनुप्रास अलङ्कार, उपमा अलङ्कार, स्वभावव्यक्ति, उत्प्रेक्ष्य, रूपकादि अलङ्काराणां प्रयोगः कुर्वन्ति। एतदासीदेव तस्य भासस्य सामान्यजीवनपरिचयः। अग्रे पश्यामः महाकविभासस्य विषये इतोपि किञ्चित् जानीमः। भासस्य 13 नाटकानि एव सन्ति। एतस्मिन् विषये कदा वयं ज्ञातुं पारयामः, अस्माकं देशः यदा आङ्ग्लजनानां मध्ये आसीत् तदा एव, आङ्ग्लजनानां शासनाधीने यदा आसीत् तदा एव टी गणपतिशास्त्री इति नाम्ना कश्चन महोदयः 1910 अथवा 1912 तमवर्षाभ्यन्तरे एव भासनाटकचक्रम् इति एकं पुस्तकस्य रचनां कुर्वन्ति, यत्र सः केवलं भासस्य नाटकानां विषये एव तत्र अस्ति, विस्तृतरूपेण वर्णितः अस्ति। तत्र सः प्रकाशनं करोति, भासस्य 13 नाटकानां विषये तत्र सः वदति। एवं सर्वाणि नाटकानि सः सङ्गृह्य त्रिबिन्द्रम् इति स्थानात् एव सः तत्सर्वं प्रकाशनं करोति। भासस्य नाटकानि वयम् अपि 4 भागेषु अपि विभक्तं कर्तुं शक्नुमः। 13 नाटकानि सन्ति, तान् 13 नाटकान् अपि वयं 4 भागेषु विभक्तं कर्तुं शक्नुमः। यथा पश्यन्तु, अत्र यथा रामायणम् अस्ति, रामायणसन्दर्भात् नाटकद्वयं, तथैव महाभारतसन्दर्भात् 7, तथैव उदयनमूलकात् 2, पुनश्च कथामूलकात् 2। सामान्यस्पष्टतां करोमि। पुनश्च रामायणसन्दर्भात् रामायणविषयान् आधारीकृत्य भासः नाटकद्वयं रचनां करोति। एकमस्ति अभिषेकनाटकं, द्वितीयमस्ति प्रतिमानाटकं।
नाटकानां विषये अहम् अग्रे एव विस्तृतरूपेण वदामि। कस्मिन् नाटके कः नायकः आसीत्, कस्मिन् नाटके का नायिका आसीत् इत्यादि विषये अपि तत्र चर्चाम् अहं कारयामि। महाभारतसन्दर्भात् सप्तनाटकानि यथा मध्यमव्याययोगः, दूतकाव्यं, कर्णधारः, दूतघटोत्कचः, पञ्चरात्रम्, उरुभङ्गः, बालचरितम्। मध्यमव्यायोगः, अत्र मध्यम अर्थात् पाण्डवानां सन्दर्भात् एव अस्ति। पाण्डुपुत्राणां मध्यमपुत्रः यः अस्ति तस्य सन्दर्भे एव अत्र चर्चां भवति। दूतकाव्यं, दूतकाव्ये महाभारतयुद्धात् पूर्वमेव पाण्डवाः कृष्णं दूतं कृत्वा एव दुर्योधनस्य समीपं प्रेषयन्ति। तस्मिन् विषये अत्र वर्णितः अस्ति। कर्णधारः इति पञ्चमम् अत्र अस्ति। कर्णस्य दानस्य महिमा विषये एव अत्र कर्णस्य दानस्य महिमा विषये एव वर्णितः अस्ति। तथैव दूतघटोत्कचः, दूतघटोत्कचमध्ये अपि तथैव वर्णितः अस्ति। दूतं कृत्वा घटोत्कचं प्रेषयन्ति, तस्मिन् विषये अत्र वर्णितः अस्ति। अग्रे पञ्चरात्रं विषये अपि महाभारतसन्दर्भात् एव अस्ति। पञ्चरात्रं युद्धात् पूर्वं दुर्योधनः एकं यज्ञं करोति। यज्ञे सः आचार्यरूपेण द्रोणाचार्यम् आह्वयति। द्रोणाचार्यः दक्षिणारूपेण दक्षिणास्वरूपं दुर्योधनं वदति, पञ्च राज्यस्य अर्धभागं प्रदातुम् एव वदति। तदा दुर्योधनम् एकं तत्र कण्डीशन् स्थापयति, शर्तम् एकं स्थापयति। यदि पञ्चरात्रि अभ्यन्तरे यदि पञ्चपाण्डवानां यदि अन्वेषणं करोति तर्हि सः अर्धराज्यं प्रदानं करिष्यति इति सः नियमं स्थापयति, शर्तं स्थापयति। अनन्तरं द्रोणाचार्यः अपि पञ्चरात्रि अभ्यन्तरे एव पाण्डुपुत्राणाम् एव अन्वेषणं करोति। सत्रानुसारं दुर्योधनः अपि आचार्याय राज्यस्य अर्धभागमपि समर्पयति। उरुभङ्गः महाभारतसन्दर्भात् एव अस्ति। उरुभङ्गमहाकाव्ये दुर्योधनस्य उरुभङ्गविषये वर्णितः अस्ति। बालचरित्रे अपि कृष्णस्य बालचरित्रविषये वर्णितः अस्ति। अत्र सामान्यरूपेण अहं चर्चां कृतवान्। प्रत्येकस्य नाटकस्य विषये अग्रे अहं विस्तृतरूपेण चर्चां करोमि। तथैव उदयनमूलकात् अस्ति, यत्र प्रतिमयोगन्धनारायणः स्वप्नवासवदत्तम् इति नाटकद्वयं प्रसिद्धं वर्तते। कदाचित् स्वप्नवासवदत्तम् इति नाटक पार्ट् 1 अपि प्रतिमयोगन्धनारायणम् अपि वक्तुं शक्नुमः, यतोहि एतस्य पूर्वविषयः एव प्रतिज्ञयोगन्धनारायणः इति नाटके वर्तते। तथैव कथामूलकात् अपि नाटकद्वयं, यथा अभिमारकं, दरिद्रचारुदत्तम् इति नाटकद्वयमपि अत्र भासस्य प्रसिद्धानि सन्ति। पुनरेकवारं वदामि, रामायणसन्दर्भात् नाटकद्वयम्, अभिषेकनाटकः, प्रतिमानाटकः। महाभारतसन्दर्भात् मध्यमव्यायागोः, दूतकाव्यं, कर्णधारः, दूतघटोत्कचः, पञ्चरात्रम्, उरुभङ्गः, बालचरित्रम्। एवं प्रकारेण सप्तनाटकानि। उदयनमूलकात् अपि नाटकद्वयं, प्रतिज्ञयोगन्धनारायणः, स्वप्नवासवदत्तं। तथैव कथामूलकात् अपि नाटकद्वयम्, अभिमारकं, दरिद्रचारुदत्तं। किञ्चित् एतत् सर्वं भवन्तः स्वस्य टिप्पणीपुस्तिकामध्ये स्थापयन्तु, यतोहि कदाचित् कस्मात् नाटकात् अपि प्रश्नः भवितुम् अर्हति। प्रथमनाटकः अस्ति रामायणसन्दर्भात् एव अभिषेकनाटकम्। अत्र अयं नाटकं नपुंसकलिङ्गे भवति। इदं नाटकं 6 अङ्कात्मकनाटकं भवति। एतद् यत् नाटकम् अस्ति अभिषेकनाटकम् इति, अत्र 6 अङ्काः सन्ति। कश्चन माम् उक्तवान् नाटकस्य अपि संक्षिप्तविवरणीं स्थापयतु इति, कश्चन मम मित्रमेव उक्तवान्। अतः तदर्थमेव अहं सम्पूर्णनाटकमेव अत्र स्थापयामि, तस्य सामान्यपरिचयमपि स्थापयामि। विगतवर्षे अपि अहं दृष्टवान् OCSTT 2021 मध्ये अपि नाटकसन्दर्भाय अथवा कश्चन तत्र नायकः आसीत् अथवा नायिका आसीत्, तस्मात् सन्दर्भात् अपि प्रश्नाः भवन्ति। अतः किञ्चित् वयम् ऐषमः इदानीं किञ्चित् गभीरतया तद् विषयं किञ्चित् पठामः। अस्तु, अभिषेकनाटकं 6 अङ्कात्मकः अस्ति। पुनश्च एकं क्षणम्, अयं भागः अत्र 6 अङ्काः सन्ति। अत्र किष्किन्ध्याकाण्डतः लङ्काकाण्डपर्यन्तं सम्पूर्णकथा संक्षेपेण वर्णितः अस्ति। अभिषेकनाटकं रामायणसन्दर्भात् रामचन्द्रस्य अभिषेकसन्दर्भे एव अत्र वर्णितः अस्ति। अत्र किष्किन्ध्याकाण्डतः आरभ्य लङ्काकाण्डपर्यन्तं सम्पूर्णकथा अत्र वर्णितः अस्ति। रामचन्द्र किष्किन्ध्यामध्ये किं करोति, अनन्तरं लङ्काकाण्डे तत्र युद्धादिविषये सर्वविषयः अत्र वर्णितः अस्ति। अन्ते रामचन्द्रस्य राजाभिषेकविषये अपि वर्णितः वर्तते। अग्रे पुनश्च अस्ति अन्ते रावणस्य वधात् परं रामस्य राजाभिषेकविषये अत्र वर्णितः अस्ति। पूर्वमेव उक्तवान्
सम्पूर्ण किष्किन्ध्याकाण्डतः अन्ते राज्याभिषेकपर्यन्तं रामचन्द्रस्य अत्र वर्णितः संक्षेपेण वर्णितः अस्ति। अतः अत्र नायकः कः भवति? नायकः रामचन्द्रः, नायिका सीता एव भवति। प्रश्नः भवितुमर्हति अभिषेकनाटकं कियत् अङ्कात्मकः? ते 6 अङ्कात्मकः। अत्र कुतः कियत् पर्यन्तं रामायणविषये वर्णितः सन्ति? न किष्किन्ध्याकाण्डतः लङ्काकाण्डपर्यन्तं वर्णितः अस्ति। द्वितीयं नाटकं वर्तते प्रतिमानाटकम् इति। प्रारम्भिकसमये भासस्य कृतिषु एव वयं द्रष्टुं पारयामः प्रतिमानां विषये। ततः पूर्वं प्रतिमानां विषये वर्णितः नास्ति कुत्रापि। अत्रापि 7 अङ्काः सन्ति प्रतिमानाटके। रामस्य जीवनम् अत्र वर्णितः अस्ति। प्रतिमानाटके किं भवति? यदा मुख्यं विषयम् अत्र कुत्र अस्ति? यदा रामचन्द्र वनवासं गच्छन्ति तदनन्तरं दशरथस्य मृत्युः भवति। तस्मिन् काले भरतः मातुलगृहे भवति। मातुलगृहात् यदा प्रत्यावर्तनं करोति तस्मिन् काले एव सः राज्यस्य प्रारम्भे एव सः यदा विश्रान्तिं नेतुम् इच्छति तस्मिन् काले एव सः पश्यति एका प्रतिमा अस्ति। तदा सः सैनिकं पृच्छति एषः कः? तदा अन्ते एव सः वदति एषः दशरथः। तस्मिन् काले सः जानाति भरतः यत् सम्पूर्णवृत्तान्तम् अपि सैन्यसकाशात् जानाति। तदा सः अपि जानाति यत् दशरथः अपि दिवं गतः, पुनश्च माता कैकेयी कारणात् अपि रामचन्द्रः अपि वनं गतवान् इत्यादि विषये ज्ञात्वा सः दुःखितः भवति। यतोहि तत्र प्रतिमानां विषये वर्णितः अस्ति, अतः प्रतिमानाटकमिति नाटकस्य नामकरणं भवति। अग्रिमः अस्ति महाभारतसन्दर्भात् मध्यमव्यायोगः। अयं नाटकमपि एकाङ्क अर्थात् अत्रापि अत्र केवलम् एकम् एव भागः अस्ति, एकात्मकः एव अयं नाटकः। मध्यमपुत्रः भीमेन घटोत्कचहस्तेन ब्राह्मणपुत्रस्य जीवनरक्षाविषये वर्णितः अस्ति। पञ्चपाण्डवानां मध्यमपुत्र यदि कर्णं योजयामः चेत् तत्र मध्यमपुत्र भीमः एव भवति। अतः तदनुगुणम् अत्र मध्यमपुत्र कः भवति? भीमः। पञ्चपाण्डवाः तु वदामः वयं, किन्तु तत्र मध्यमपुत्र यदा कदापि प्रश्नः आगच्छति तदा अर्जुनः इति न भवति, तत्र भीमसेनः एव भवति। भासस्य नाटकानुगुणं तत्र भीमसेनस्य तस्य पुत्रः घटोत्कचः हस्तेन ब्राह्मणपुत्रस्य जीवनरक्षां करोति। अयं वृत्तान्तः एव मध्यमव्यायोगः इति नाम्ना नाटके एव वर्णितः अस्ति। यदि अस्मिन् सन्दर्भे कः नायकः इति पृच्छति चेत् तत्र लेखितुं शक्नुमः भीमसेनः इति। पुनश्च मध्यमव्यायोगः नाटकः कस्मात् सन्दर्भात् अस्ति इत्युक्ते महाभारतसन्दर्भात् अस्ति इति वक्तुं शक्नुमः। अग्रिमः प्रश्नः दूतवाक्यम्। अयं नाटकः अपि एकाङ्कीरूपकं भवति। रूपकः अर्थात् नाटकम् इति ज्ञातुं अवगच्छन्तु। रूपकः अर्थात् अपि केचन अपि संशयः भवन्ति। रूपकः अर्थात् नाटकम्। एक अङ्कात्मकः एव अयं नाटकः वर्तते। अत्र कृष्णः पाण्डवानां दूतरूपेण सन्धिप्रस्तावं नीत्वा दुर्योधनं निकषा गमनविषये वर्णितः अस्ति। यदा युद्धात् पूर्वं तदा किं भवति? श्रीकृष्णः पञ्चपाण्डवानाम् एकं प्रस्तावं स्वीकृत्य दूतरूपेण गच्छति दुर्योधनस्य समीपे। सः केवलं वदति भवान् सम्पूर्णं राज्यं तस्य कृते मा ददातु, केवलं 5 ग्रामाः ददातु। 5 ग्रामाः प्राप्ते परमपि सः सन्तोषेण सानन्दं स्थास्यति इति। तदा दुर्योधनः तस्य प्रस्तावम् अर्थात् कृष्णस्य प्रस्तावं प्रत्याख्यानं करोति, पुनश्च तमपि बन्धिं कर्तुमपि प्रयासं करोति। यस्मात् कारणात् दूतरूपेण श्रीकृष्णः गच्छति, तस्मात् कारणात् अस्य नाटकस्य नाम दूतकाव्यम् इति भवति। कदाचित् प्रश्नः भवितुमर्हति दूतकाव्यं नाटके कः नायकः? तदा लिखितुं पारयामः दूतवाक्यम् इति नाटके नायकः अत्र भवति श्रीकृष्णः इति। एक अङ्कात्मकः एव भवति, यतोहि केवलं कृष्णः प्रस्तावं नीत्वा गच्छति, तत्र प्रत्याख्यानं भवति, अतः एकस्मिन् अङ्के एव सम्पूर्णनाटकं समाप्तं भवति। अग्रिमः प्रश्नः कर्णभारम् इति। नामम् एव दृष्ट्वा एव ज्ञातुं पारयामः महाभारतसन्दर्भात् अस्ति, यतोहि कर्णः तु सत्ययुगे न आसीत् अथवा रामायणयुगे अपि न आसीत्। अतः नाटकः सम्पूर्णरूपेण महाभारतसन्दर्भात् एव अस्ति, द्वापरयुगात् एव अस्ति। कर्णस्य विषये अत्र वर्णितः अस्ति, कर्णस्य महानताविषये। यथा कर्णः युद्धसमये स्वस्य कवचकुण्डलम् इन्द्राय प्रयच्छति, तस्मिन् विषये एव वर्णितः अस्ति। कर्णः एतादृशप्रदानात् परम् अपि सः किमपि प्रतिदानं न स्वीकरोति।
यस्मात् कारणात् कर्णस्य भारम् अधिकं भवति। भारम् इत्युक्ते अत्र भवति महिमा, कर्णस्य दानस्य महिमा इतोपि वर्धनं भवति। यस्मात् कारणात् तस्मै इन्द्रः किं करोति, पुनश्च प्रतिदानरूपेण तस्मै एकम् अस्त्रमपि प्रयच्छति। यतोहि कर्णस्य दानविषये इन्द्राय, ब्राह्मणवेषधारी इन्द्राय कर्णः कवचं कुण्डलं ददाति, अतः अस्मिन् विषये एव अत्र वर्णितः अस्ति। तस्मात् कारणात् अस्य नाटकस्य नाम कर्णभारम् इति भवति। एकाङ्कीरूपकः अर्थात् एक अङ्कात्मकः एव अयं नाटकः वर्तते। दूतघटोत्कचः, अत्रापि तथैव विषयः वर्णितः अस्ति महाभारतसन्दर्भात्। यदा युद्धे अभिमन्युः मृत्युः भवति, अर्जुनस्य पुत्रः अभिमन्युः, तस्य मृत्युः पश्चात् श्रीकृष्णः घटोत्कचं दूतरूपेण धृतराष्ट्रं निकषा प्रेषयति, किन्तु तस्य उपेक्षां करोति दुर्योधनः। युद्धं तत्रैव समाप्तं भवतु, यथा ते पाण्डवाः इच्छन्ति तथैव तेषां कृते पञ्चग्रामाः भवन्तः प्रयच्छन्तु, एवम् उक्त्वा सः घटोत्कचं दूतरूपेण अभिमन्युः मृत्युपरं धृतराष्ट्रं निकषा प्रेषयति, किन्तु तत्र दुर्योधनो भवति, सः तस्य उपेक्षां कृत्वा तं प्रेषयति। अतः दूतरूपेण घटोत्कच गच्छति, अतः तस्य नाम्ना एव अयं नाटकः दूतो घटोत्कचः अपि अस्ति। अयं नाटकः अपि एक अङ्कात्मकः वर्तते, केवलम् अत्र संवादात्मक एव वार्ता वर्तते। अग्रिमः पञ्चरात्रं विषये अपि तदापि किञ्चित् सामान्यरूपेण उक्तवान्। अयं नाटकः 3 अङ्कात्मकः वर्तते। अत्र किं भवति, प्रथमाङ्के दुर्योधनः महाभारतयुद्धात् पूर्वम् एकं यज्ञस्य आयोजनं करोति। तस्मिन् यज्ञविषये एव प्रथमाङ्के वर्णितः अस्ति। पुनश्च द्वितीय अङ्के दुर्योधनाय द्रोणाचार्यः राज्यस्य अर्धभागम् एव याचनां करोति। तदा एव दुर्योधनः एकं सत्रं तत्र स्थापयति। तत्र किं वदति, यदि भवान् 5 रात्रि अभ्यन्तरे यदि पाण्डुपुत्राणां यदि अन्वेषणं कृत्वा तेषां दर्शनं करोति, तर्हि भवतः कृते अहं राज्यस्य अर्धभागं दास्यामि इति। 5 रात्राभ्यन्तरे द्रोणाचार्यः अपि पञ्चपाण्डवानाम् अन्वेषणं कृत्वा तेषां दर्शनम् अपि करोति, स्वयं करोति, पुनश्च दुर्योधनस्य अपि करोति। यस्मात् कारणात् द्रोणाचार्यः सम्पूर्णराज्यस्य अर्धभागमपि प्राप्नोति। अतः यतोहि 5 रात्रि केवलं पञ्चपाण्डवानाम् अन्वेषणविषये अत्र वर्णितः अस्ति, अतः अयं नाटकः पञ्चरात्रम् इति कारणेन नाम्ना अपि प्रसिद्धः वर्तते। अनन्तरम् अङ्कः वर्तते, अनन्तरं रूपकः वर्तते उरुभङ्गः इति। उरु अर्थात् उत्कलभाषायां वदति जङ्घ इति। तत्र भङ्ग इति शब्दस्य अर्थं भवति भग्नः। कस्य उरुभग्नं भवति? वयं सर्वे जानीमः, महाभारतयुद्धे उरुभङ्गः दुर्योधनस्य भवति। यतोहि तत्र गदायुद्धे नियमः नास्ति एव उरु मध्ये प्रहाराय, किन्तु तत्र भीमसेनः दुर्योधनस्य उरुं परि एव तत्र प्रहारं करोति, यस्मात् कारणात् तस्य उरुः भग्नः भवति। अयं नाटकः अपि महाभारतसन्दर्भात् अस्ति, पुनश्च एक अङ्कात्मकः एव वर्तते। अग्रिमं नाटकं वर्तते बालचरितं। बालचरितं कस्य बालचरितं नाम श्रीकृष्णस्य बालचरितम्। अत्र प्रभु श्रीकृष्णस्य बालचरितम् अत्र अत्यन्तसुन्दररूपेण वर्णनं करोति भाषा। सम्पूर्णनाटकं महाभारतयुद्धसन्दर्भे एव वर्तते, किन्तु अन्तिमम् अयं नाटकः केवलं श्रीकृष्णस्य जन्मसन्दर्भे एव वर्णितः अस्ति। अन्यथा अन्ये सर्वे विषयाः पञ्चपाण्डवानां विषये वर्णितः अस्ति। अत्र इदं नाटकं 5 अङ्कात्मकः वर्तते। श्रीकृष्णस्य जन्मतः कंसवद्धपर्यन्तम् अत्र सम्पूर्णरूपेण वर्णितः अस्ति। अयं नाटकः अपि अत्रापि नायकः भवति बालचरितम् इति नाटके श्रीकृष्णः। अग्रिमं नाटकम् अस्ति प्रतिज्ञयोगन्धनारायणः। अत्र वयं सर्वे जानीमः, भासस्य सर्वोत्तमकृतिषु कश्चन अत्यन्तं महत्त्वपूर्णकृतिः भवति स्वप्नवासबद्धतं। तस्य पार्ट् 1 इति वयं प्रतिज्ञायोगन्धनारायणनाटकं वक्तुमपि पारयामः। यतोहि स्वप्नवासबद्धते ये केऽपि विषयाः वर्णिताः सन्ति, तस्य पूर्वरूपम् एव भवति प्रतिज्ञयोगन्धनारायणः। अयं रूपकः
चत्वार अङ्कात्मकः एव वर्तते। अत्र चत्वार अङ्काः सन्ति। अत्र नायकः भवति उदयनः, पुनश्च अत्र नायिका भवति वासवदत्ता। उभयोः प्रेमविषये अत्र वर्णितः अस्ति। पुनश्च योगेन्द्रनारायण अपि कश्चन महान् नायकः आसीत्। अनन्तरं विवाहात् परं का स्थितिः भवति तस्मिन् विषये, तस्मात् कारणात् सः कथं स्वस्य राज्यम् अपि नष्टं भवति तस्मिन् विषये अपि अत्र वर्णितः अस्ति। यदि कदाचित् प्रश्नः भवति प्रतिज्ञयोगेन्द्रनारायणनाटकस्य नायकः कः, तर्हि तत्र वक्तुं पारयामः उदयनः, पुनश्च नायिका का वासवदत्ता इति। अग्रिमं गच्छामः। स्वप्नवासवदत्तं भासस्य सर्वोत्तमनाटकः वर्तते अयम्। अत्र षडङ्कात्मकं नाटकः अस्ति। अत्र भासस्य प्रसिद्धं नाटकं पूर्वमेव उक्तवान्। अत्र योगेन्द्रनारायणः वासवदत्तयाः मृत्युप्रवादं प्रसार्य उदयनं पद्मावत्यां समं विवाहं कारयति। उदयनस्य अपहृतराज्यं पुनश्च प्राप्तिविषये अत्र वर्णितः अस्ति। अहं सम्पूर्णरूपेण एतत् नाटकं पठितवान्। अत्र किं भवति, प्रारम्भिकसमये योगेन्द्रनारायणः यः तत्र मन्त्री अस्ति, सः प्रारम्भिकसमये तत्र एकं प्रपञ्चं कृत्वा वासवदत्तायाः मृत्युविषये तत्र वर्णनं करोति। अनन्तरं पुनः उदयनेन सह पद्मावत्याः विवाहं कारयति। विवाहात् परम् उदयनः स्वराज्यम् अपहृतः कश्चन कृतवान्, उदयनस्य राज्यं, तद् राज्यमपि सः पुनः प्राप्तिः करोति इत्यादि सर्वेषु विषयेषु अपि अत्र वर्णितः अस्ति। पञ्चम अङ्के किं भवति, उदयनः स्वस्य स्वप्ने एव वासवदत्तयाः दर्शनं करोति। तस्मात् कारणात् एव नाटकस्य नाम स्वप्नवासवदत्तम् इति अस्ति। बहु अत्यन्त उत्तमं नाटकमेव वर्तते। अग्रिममस्ति चारुदत्तं। चारुदत्तं मध्ये किम् अस्ति, निर्धनब्राह्मणः चारुदत्तः वसन्तशनयः नाम्ना वेश्यया सह एव प्रणयविवाहे विषये वर्णितः अस्ति। अत्र पुनश्च भरतवाक्यं नास्ति, पुनश्च इयं कथा अपि पूर्णा नास्ति, अर्धमेव अत्र कथा अस्ति। तथापि चारुदत्तम् इति तस्य कश्चन कृतिः वर्तते। अग्रिमे गच्छामः। यदि प्रश्नः भवति चारुदत्तनाटकस्य नायकः कः अथवा नायिका का, नायिका वसन्तसेना अस्ति, पुनश्च नायकः भवति निर्धनब्राह्मणः चारुदत्तः। अभिमारकं तस्य अन्तिमं नाटकम् अस्ति। कथासन्दर्भात् एव अस्ति, सम्पूर्णकाल्पनिका वर्तते। षडङ्कात्मक एव नाटकम् अस्ति। अत्र राजकुमारः अभिमारकः अत्र नायकः भवति, पुनश्च कुन्तीभोजस्य पुत्री यः अस्ति कुरङ्ग्या, सः एव अत्र नायिका भवति। उभयोः प्रेमविवाहविषये एव अत्र संक्षेपेण एव वर्णितः अस्ति। अतः एतत् सर्वमेव आसीत् भासस्य कृतीनां विषये सामान्यपरिचयः। आशा करोमि भवन्तः अपि सुखेन एतत् सर्वमपि चर्चासन्दर्भे भागं गृहीतवन्तः। अग्रिमदिवसे वयम् अत्र प्रश्नोत्तराणां सन्दर्भे अपि वयं वीडियो आनयामः। तत्रापि इतोपि चर्चां कर्तुं शक्नुमः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्।